उवाच शृणुदेव प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डी जापः शुभो भवेत् न कवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सुषुप्तम् नापि ध्यानम् च न न्यासो न च वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवी देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन सोयोनिर्व पार्वती मारणम् मोहनम् वश्यम् मनोश्चाटनादिकम् पाठमात्रेण संसिद्ध्ये कुञ्जिकास्तोत्रमुत्तमम् ॐ ऐं ह्रीं क्लीं चामुण्डाय विद्महे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विद्महे ज्वल हं सं लं छं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमः कैटभहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुम्भान्त्रे च निशुम्भासुरघातिनि जागर्ताम्नि महादेवी जपं सिद्धिं कुरुष्व मे ऐकारी सृष्टिरूपाय ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तुते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्छे च भयदारित्यं नमस्ते मन्त्ररूपिणी धाम ह्रीं धूम दुर्जटे पत्नी वां वीं वूं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुंकार रूपिण्ये जम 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 वनादिनी ब्रां ह्रीं भूं भैरवी भद्रे वान्नेते नमो नमः अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं छं धिजाग्रं त्रोटय त्रोटय दीप्तं गुरु गुरु स्वाहा पां पीं पूं पार्वती पूर्णा खां ह्रीं खूं खेचरी तथा शां श्रीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्यरोधनं यथा न तस्य जायते सिद्धिररण्यरोधनं यथा। जय जय श्री रुद्रयामरे गौरी तन्त्रेषु पार्वती संवादे कुञ्जिकास्तोत्रम् ॐ तत्सत्।